यथात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मे भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षमन्युभयक्रोधैर्मुक्तो यः स च मे प्रियः अनपेक्षः सुचित्तक्षा उदासीनो गतव्यतः सर्वारम्भफलत्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभफलत्यागी भक्तिमान् यः स मे प्रियः मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो